శ్రీ సూర్యశతకము మయూర విరచితము మండల వర్ణనం 73వ శ్లోకం. యజ్ఞాయో బీజమహ్నాం అపహతతిమిరం చక్షుషామంజనం యద్వారం యన్ముక్తిభాజాం యదఖిల భువన జ్యోతిషాం ఏకమోకః యదృష్ట్యంభో నిధానం ధరణిరససుధాపానపాత్రం మహద్య దిశ్యాదీశస్య భాసాం తదవికలమలం మంగళం మండలం వః. వేలావర్ధిష్ణు సింధోః వయ ఇవ ఖమివార్ధోద్గతాగ్ర్యగ్రహోడు స్తోకోద్భిన్నస్వచిహ్న ప్రసవమివ మధో రాస్యమస్యన్ననాంసి ప్రాతః పూష్ణో శుభాని ప్రశమయతు శిరశేఖరీభూతమద్రేః పౌరస్త్యస్త్యోద్గభస్తిస్తిమిత తమః ఖండనం మండలం వః. ప్రత్యుప్తః సప్తహేమో జ్వలరుచిరచలః పద్మరాగేణ యేన జ్యాయః కింజల్కపుంజం యదలికులసితేరంబరేందీవరస్య కాలవ్యాళస్సచిహ్నం మహితతమమహో మూర్ధిరత్వం మహద్య దీప్తాంశోః ప్రాతరవ్యాత్ తదవికలజగన్మండలం మండలం వః. కస్త్రాతారకాణాం పతతి తనురవస్యాయ బిందుర్యధేందుర్నిద్రాణాదృక్స్మరారే రురసి మురరిపోః కౌస్తుభో నోద్గభస్తిః వహ్నేసాపహ్నవైనద్యుతిరుదయగతే యత్ర తన్మండలం వో మార్తాండియం పునీతా దివి భువి చ తమాంసీవముష్ణన్మనామహాంసి యత్ప్రాచ్యాం ప్రాచ్యకాస్తి ప్రభవతి చ యతః ప్రాచ్యసా ఉజ్జిహానాదిద్ధం మధ్యే యదహ్నో భవతి తతరుచా येन చోత్సాద్యతే యత్పర్యాయేణ లోకాత్ ప్రతవతి జగతాం యచ్చ తద్వో విశ్వానుగ్రాహి విశ్వం సృజతపి చ రవేర్మండలం ముక్తయేస్తు. శుష్యంత్యూఢానుకారా మకరవసతయో మారవీణాం స్థలీనాం ఏనోత్తప్తా స్ఫుటంతో చటితి తిలతులాం యాంచగేంద్రాయుగాంతే తచ్చండాం సోరకాండ త్రిభువనదహనా శంకయా ధామకృత్స్నం సంహృత్యాలోకమాత్రం ప్రలఘువిదధత్స్మాన్ముదే మండలం వః. యద్యుద్యానవాప్యాం బహుళతమః పంకపూరం ప్రోద్భిన్నం పత్రపార్శ్వే శ్వవిరళమరుణఛాయయా విస్ఫురంత్యా కళ్యాణాని క్రియాద్వః కమలమివ మహన్మండలం చండభానోరన్వితం తృప్తిహేతో రసకృదలికులాకారిణా రాహుణా యత్.
चक्षुर्दक्षद्विषो यन्न तु दहति परं पूरयत्येव कामं नास्तं जुष्टं मरुद्भिर्यदिह नियमिनां यानपात्रं भवाब्धौ यद्वीतश्रान्तिसद्भ्रमदपि जगतां भ्रान्तिमभ्रान्तिहन्ति भ्रद्नस्याव्याद्विरुद्धक्रियमपि विहिताधायि तन्मण्डलं वः मण्डलवर्णनं सम्पूर्णम् अध रविवर्णनम् सिद्धैः सिद्धान्तमिश्रं श्रितविधिविबुधैश्चारणैश्चाटुगर्भं गीत्या गन्धर्वमुख्यैर्मुहुरहिवतिभिः यातु दानैर्यतात्मा सार्धं साध्यैर्मुनीन्द्रैर्मुदिततममनो मोक्षिभिः पक्षपातात् प्रातः प्रारभ्यमाणस्तुतिरवतु रविर्विश्ववन्द्योदयो वः भासामासन्नभावादधिकतरपटोश्चक्रवालस्य पातापाच्छेदादच्छिन्नगच्छत्तुरगखुरपुटन्यासनिस्यङ्कटङ्कैः निस्सङ्गस्यन्दनाग्रभ्रमणनिकषणात् पातु वस्त्रिप्रकारं तप्तांसुस्तत्परीक्षा वर इव परितः पर्यटन्हाटकाद्रिम् नो शुष्कं नाकनद्या विकसितकनकाम्भोरुहं भ्राजितं तु प्लुष्टानैवोपभोग्या भवति भृशतरं नन्दनोद्यानलक्ष्मीः नो शृङ्गाणि धृतानि धृतममरगिरेः कालधौतानि धौता निर्धन्धा मध्युमार्गे मृदयति दयया यत्र सोऽव्याधिनो वः ध्वान्तः सैवान्तहेतुर्न भवति मलिनैकात्मनः पाप्मनोऽपि प्राक्पादोपान्तभाजां जनयति न परं पङ्कजानां प्रबोधं कर्तानि हि श्रेयसानाम् अपि तु न खलु यः केवलं वानराणां सोऽव्यादेकोज्जमेच्छा विहितबहुबृहद्विश्वकार्योर्यमावः लोटन्लोष्टाविचेष्टश्रितशयनतलो निःस्पृहीभूतदेह सन्देही प्राणितव्ये सपदि दश दिशः प्रेक्षमाणोऽन्धकारं निःश्वासायासनिष्ठः परमपरवशो जायते जीवलोक शोकेनेवान्यलोकाभ्युदय कृतिगते यत्र सोऽर्को वताद्वः क्रामन्लोलोऽपि लोकांस्तदुपकृतिकृतावाश्रितः स्थैर्यकोटिं नॄणां दृष्टिं विजिह्वां विदधडपि करोत्यन्तरत्यन्तभद्रां यस्तापस्यापि हेतुर्भवति नियमिनामेकनिर्वाणदायी भूयात् सत्प्रागवस्थाधिकतरपरिणामोदयोऽर्कः श्रियैवः व्यापन्नत्तुर्न कालो व्यभिचरति फलं नौषधिवृष्टिरिष्टा नेष्टैः विस्पृप्यन्ति देवा न हि वहति मरुन्निर्मला भानि आशास्यन्ता न भिन्दद्व्यवधिमुदधयो बिभ्रति क्ष्माभृतक्ष्मां यस्मिन् त्रैलोक्यमेवं न चलति तपतिस्तात् स सूर्यः श्रियैवः कैलासे कृत्तिवासा विहरति विरहत्रा स देहोढकान्तः
श्रान्तस्येते महाहावधिजलधिविना छद्मना पद्मनाभः योगोद्योगैकतानो गमयति सकलं वासरं स्वं स्वयंभूर्भूरित्रैलोक्यचिन्ता भृतिभुवनविभौ यत्र कास्वंसवो व्यात् एकद्यन्मण्डलम्भे एकद्यन्मण्डलम् एकद्यन्मण्डलम्भे तपति दिनकृतस्था रुचोच्छीर्ष्यानिद्योतो एकद्यन्मण्डलम्भे तपति दिनकृतस्था रुचोच्छीर्ष्यानिद्योतं ते तानि सामान्ययमपि पुरुषो मण्डलेणुर्यजूंषि एवं यं वेद वेदत्रितय मयमयं वेदवेदी समग्रो वर्गस्वर्गो प्रकृतिप्रविकृतिः सोऽस्तु सूर्यश्रियैवः वर्गस्वर्गापरवर्गो अपकृतिरविकृतिः सोऽस्तु सूर्यश्रियैवः नाकोकः प्रत्यनीकक्षतिपटुमहसां वासमाग्रेसराणां सर्वेषां साधुपातां जगदिदमदिते रात्मजत्वे समेऽपि नादित्याभिधानं निरतिशयगुणैरात्मनिन्यस्तु मस्तु स्तृत्यस्त्रैलोक्यवन्दै त्रिदशमुनिगणैः सोऽस्तु सूर्यश्रियैवः भूमिन्धाम्नोऽभिवृष्ट्या जगति जलमयीं सावनीं संसृतावप्याग्नेयीं दाहशक्त्या मुहुरपीजमानात्मिकां प्रार्थिताद्धैः लीनामाकाश एवामृतकरघटितां ध्वान्तनक्षण्य पर्वा न्येवं सूर्योष्टभेदाम्भमिव भवतः पातु बिभ्रस्वमूर्तिम् प्राक्कालो निद्रपद्माकर परिमिलनाविर्भवत्पादशोभो भक्त्या त्यक्तोरुशोकोद्गति दिवि विनता सूनुना नीयमानः सप्तास्वाप्ता परान्तान्यधिकमधुरयन्यो जगन्ति स्तुतोरं देवै देवः सपायादपर इव मुरारातिरह्नां पतेर्वः यः स्रष्टा पाम्पुरस्तादचलवरसमभ्युन्नतेर्हेतुरेको लोकानां यस्त्रयाणां स्थितुपरिवरन् दुर्विलङ्घ्येन धाम्ना सज्जसिज्जै प्रसन्नति शुभचतुराशा मुखस्ताद्विभक्तो द्वेधा वेधा इवाविष्कृतकमलरुचिः सोर्चिषामाकरो वः सौद्रिद्यूर्वीनदीशा धिसति दश दिशो दर्शयन् दादृशो यद् सादृश्यं दृश्यते नो सदश शतदृशि त्रैदशेयस्य देशे देप्तांसुर्वस्स दिस्यादशिवयुगदश दर्शितद्वादशात्मा शास्त्यस्यान् शर्म यस्य शयविदश दतिसदन्दसूकाशनाज्यः 94 सौद्रिद्युर्वीनदीशा धिसति दशदितो
दर्शयन् प्राग्दृशोय सादृश्यं दृश्यते नो सदशशतदृशित्रैदशे यस्य देशे दीप्तासुर्वसदिस्याद शिवयुगदश दर्शितद्वादशात्मा सप्तस्वान् शर्म यस्य श्रियविदत्ति स याद्धन्दसूकासनाज्यः तीर्थानि व्यर्थकानि ह्रदन द सरसी निर्घराम्भोजिनीनां नोदन्वन्तोऽनुदन्ति प्रतिभयमशुभं शब्भपातानुबन्धे आपो नाकापगाय अपि कलुषमुषो मज्जतां नैव यत्र त्रातुं व्यातेऽन्यलोका सदिशतु दिवसस्यैकहेतुर्हितं वः एतत्पातालपङ्कप्लुतमिव तमसा प्रत्कर्यं निरवगति तथा लक्षणं सुप्तमन्तः यदृक्षुष्णे पुरस्तान्निशि निखिलं जायते तादृगेव त्रैलोक्यं यद्वियोगादवतु रविरसौ सर्गतुल्योदयो द्वीपेयोस्ताचलोऽस्तिद्भवति खलु स एव परत्रोदयाद्रिर्यायामिन्युज्ज्वलेन्दु द्युतिरिहदि वसोऽन्यत्र तीव्रा तपःसः यद्वस्यो देशकाला विधिनियमयतो नोतुद्यं देशकाला भव्यात्सस्वप्रभुत्वा हितभुवनहितो हेतुरह्नामिनो वः व्यग्रैरग्रग्रहोडु ग्रसनगुरुभरैर्नो समग्रैरुदग्रैः प्रत्यग्रैरीषदुग्रैरुदयगिरिगतो गोगणैर्गौरयन् गाम् उद्गाढाचीर्विलीनामरनगरनगग्रावगर्भामिवाह्ना मग्रे योग्रे विधत्ते ग्लपयुतु गहनं स ग्रहग्रामणीर्वः यो निस्साम्नां विधाता मधुरिपुरजितो धूर्जटिः शङ्करोऽसौ मृत्युः कालोलकायाः पतिरपि धनदः पावको जातवेदाः युद्धं संज्ञाडविद्धादि वदमृतभुजां या यदृच्छा प्रवृत्तास्तासामेवाभिधेयो अनुगत गुणगणैर्यस्य सूर्यो वताद्वः देवः किं बान्धवः स्यात् प्रियसु हृदधवाचार्याहो स्विदर्यो रक्षाचक्षुर्नुदीपो गुरुरुत जनको जीवितं बीजमोजः एवं निर्जीयते किह किमिति न जगतां सर्वदा सर्वदोऽसौ सर्वाकारोपकारी दिशतु दशशताभिसुरभ्यर्थितं वः रविवर्णनं सम्पूर्णं फलश्रुतिः अथ फलश्रुतिः चत्वारं सत्प्रभायास्त्रयमध च पुनर्वाजिनां षट्कमुक्तं पश्चान्नेतुर्दिषट्कं पुनरपि च दशस्यन्दनस्यैकमुक्तं भूयोष्टामण्डलस्य स्फुटमध च रवेर्विंशति श्रीमयूरे नेद्धं प्रातः पठेद्यः शतकमनुदिनं सूर्यसायुज्यमेति श्लोकान् लोकस्य भूचे शतमिति रचितान् श्रीमयूरेण भक्त्या युक्तश्चैतान् पठेद्यः सकृदपि पुरुषः सर्वपापैर्विमुक्तः आरोग्यं सत्कवित्वं श्रियमतुलम् अतुलबलं कान्तिमायुः प्रकर्षं विद्याम् ऐश्वर्यमद्धं वरमपि लभते सूर्यप्रसादात्। श्रीसूर्याय नमः। ॐ तत्सत्। फलश्रुतिसम्पन्नम्।